ओम श्री गोदादेवी अष्टोत्तर शतनामावली। श्री विष्णुचित्तकुलनंदन कल्पवल्ली श्रीरंगराज हरिचंदन योग दृश्यां साक्षात् क्षमां करुणया कमलामिवान्यां गोदामनन्य शरणः शरणं प्रपद्ये। ओम श्रीरंगनायक्यै नमः। ओम गोदायै नमः। ओम विष्णुचित्तात्मजायै नमः। ओम सत्यै नमः। ओम गोपीवेषधरायै नमः। ओम देव्यै नमः। ओम भूसुतायै नमः। ओम भोगशारण्यै नमः। ओम तुलसीकानोद्भुतायै नमः। ओम श्रीधन्विपुरवासन्यै नमः। ओम भट्टनाथप्रियकर्यै नमः। ओम श्रीकृष्णहितभोगिन्यै नमः। ओम अमुक्तमाल्यदायै नमः। ओम बालायै नमः। ओम रंगनाथप्रियायै नमः। ओम परायै नमः। ओम विश्वंभरायै नमः। ओम करालापायै नमः। ओम यतिराजसहोदर्यै नमः। ओम कृष्णानुरक्तायै नमः। ओम सुभगायै नमः। ओम सुलभश्रियै नमः। ओम सुलक्षणायै नमः। ओम लक्ष्मीप्रियसख्यै नमः। ओम श्यामायै नमः। ओम दयांशितधृगञ्चलायै नमः। ओम फल्गुण्याविर्भवायै नमः। ओम रम्यायै नमः। ओम धनुर्मासकृतव्रतायै नमः। ओम चम्पकाशोकपुन्नाग मालतीविलसत्कचायै नमः। ओम आकारत्रयसम्पन्नायै नमः। ओम नारायणपदाश्रितायै नमः। ओम श्रीमदष्टाक्षरी मन्त्रराजस्थितमनोरथायै नमः। ओम मोक्षप्रदाननिपुणायै नमः। ओम मनुरत्नाधिदेवतायै नमः। ओम ब्रह्मण्यायै नमः। ओम लोकजनन्यै नमः। ओम लीलामानुषरूपिण्यै नमः। ओम ब्रह्मज्ञानप्रदायै नमः। ओम मायायै नमः। ओम सच्चिदानन्दविग्रहायै नमः। ओम महापतिव्रतायै नमः। ओम विष्णुगुणकीर्तनलोलुपायै नमः। ओम प्रपन्नार्तिहरायै नमः। ओम नित्यायै नमः। ओम वेदसौधविराहिण्यै नमः। ओम श्रीरंगनाथ माणिक्यमञ्जुर्यै नमः। ओम मञ्जुभाषिण्यै नमः। ओम पद्मप्रियायै नमः। ओम पद्महस्तायै नमः। ओम वेदान्तद्वयबोधन्यै नमः। ओम सुप्रसन्नायै नमः। ओम भगवत्यै नमः। ओम श्रीजनार्दनदीपिकायै नमः। ओम सुगन्धवदनायै नमः। ओम चारुरङ्गमङ्गलदीपिकायै नमः। ओम ध्वजवज्राङ्कुशाब्जाङ्क मृदुपादतलाञ्चितायै नमः। तारकाकारणखरायै नमः। ओम प्रवाळमृदुलाङ्गुन्यै नमः। ओम कूर्मोपमेय पादोद्वभागायै नमः। ओम शोभनपार्शिकायै नमः। ओम वेदार्धभावतत्त्वज्ञानायै नमः। ओम लोकाराध्याङ्घ्रिपङ्कजायै नमः। ओम आनन्दबुद्बुदाकार सुगल्भायै नमः। ओम परमाणुकायै नमः। श्रियोज्ज्वल धृतपादाङ्गुलि शोभित। ओम तेजश्रियोज्ज्वल धृतपादाङ्गुलि सुभूषितायै नमः। ओम मीनकेतनतुनीर चारुजङ्घाविराजितायै नमः। ओम ककुद्वज्जानुयुग्माढ्यायै नमः। ओम स्वर्णरम्भाभासिक्तायै नमः। ओम विशालजघनायै नमः। ओम पीनशुश्रोण्यै नमः। ओम मणिमेखलायै नमः। ओम आनन्दसागरावर्तगम्भीराम्भोज नाभिकायै नमः। ओम भास्कद्वरित्रिकालायै नमः। ओम चारुजगत्पूर्णमहोदर्यै नमः। नववल्ली रोमराज्यै नमः। ओम सुधाकुम्भायितस्तन्यै नमः। ओम कल्पमाला निभभुजायै नमः। ओम चन्द्रखण्डन काञ्चितायै नमः। ओम सुप्रवासाङ्गुलीन्यस्तमहारत्नाङ्गुलीकायै नमः। ओम नवारुणप्रवाळाभ पाणिदेशसमञ्चितायै नमः। ओम कम्बुकण्ठ्यै नमः। ओम सुचुरुकायै नमः। ओम बिम्बोष्ठ्यै नमः। ओम कुन्ददन्तयुगे नमः। ओम कारुण्यरस निष्यन्द नेत्रद्वय सुशोभितायै नमः। ॐ मुक्ताशुचस्मितायै नमः। ॐ चारुचाम्पेयनिभनासिकायै नमः। ॐ दर्पणाकार विपुल कपोलद्वित याञ्चितायै नमः। ॐ अनन्तार्कप्रकाशोद्यन्मणि ताटङ्कशोभितायै नमः। ॐ कोटिसूर्याग्निसङ्काश नानाभूषणभूषितायै नमः। ॐ सुगन्धवनदायै नमः। ॐ शुभ्रुवे नमः। ॐ अर्धचन्द्रललाटिकायै नमः। ॐ पूर्णचन्द्राननायै नमः। ॐ नीलकुटिलालक शोभितायै नमः। ॐ सौन्दर्यसीमायै नमः। ॐ विलसत्कस्तूरितिलकोज्ज्वलायै नमः। ॐ धगद्धगायमानोद्यन्मणि सीमन्तो भूषणायै नमः। ॐ ॐ जाज्वल्यमानसरत्नदिव्यचूडावतंसकायै नमः। सूर्यार्धचन्द्रविलसद्भूषणञ्चित वेणिकायै नमः। ॐ अत्यर्कानलतेजोधिमणि कञ्चुकधारण्यै नमः। ॐ सद्रत्नाञ्चितविद्योत विद्युत्कुञ्जाभचाटिकायै नमः। ॐ नानामणिगणाकीर्ण हेमाङ्गदसुभूषितायै नमः। ॐ कुङ्कुमागरुकस्तूरि दिव्यचन्दन चर्चितायै नमः। ॐ स्वोचितौज्ज्वल्य विविध विचित्रमणिहारण्यै नमः। ॐ असङ्ख्येय सुखस्पर्श सर्वातिशयभूषणायै नमः। ॐ मल्लिका पारिजातादिदिव्यपुष्पस्रगञ्चितायै नमः। ॐ श्रीरङ्गनिलयायै नमः। ॐ पूज्यायै नमः। ॐ दिव्यदेशसुशोभितायै नमः। इति श्रीगोदा अष्टोत्तरशतनामावलिः।